अथ श्री गोदा अष्टोत्तरशतनामवलिः। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ मधोक्षजाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीकृष्णपरब्रह्मणे नमो नमः। ॐ श्रीरङ्गनायक्यै नमः। ॐ गोदायै नमः। ॐ विष्णुचित्तात्मजायै नमः। ॐ सत्यै नमः। ॐ गोपीवेषधरायै नमः। ॐ देव्यै नमः। ॐ भूसुतायै नमः। ॐ भोगशालिन्यै नमः। ॐ तुलसीकाननोद्भूतायै नमः। ॐ श्रियै नमः। ॐ धन्विपुरवासिन्यै नमः। ॐ भट्टनाथप्रियकर्यै नमः। ॐ श्रीकृष्णहितभोगिन्यै नमः। ॐ आमुक्तमाल्यदायै नमः। ॐ बालायै नमः। ॐ रङ्गनाथप्रियायै नमः। ॐ परायै नमः। ॐ विश्वम्भरायै नमः। ॐ कलालापायै नमः। ॐ यतिराजसहोदर्यै नमः। ॐ कृष्णानुरक्तायै नमः। ॐ सुभगायै नमः। ॐ सुलभश्रियै नमः। ॐ सलक्षणायै नमः। ॐ लक्ष्मीप्रियसख्यै नमः। ॐ श्यामायै नमः। ॐ दयाञ्चितदृगञ्चलायै नमः। ॐ फल्गुण्याविर्भवायै नमः। ॐ रम्यायै नमः। ॐ धनुर्मासकृतव्रतायै नमः। ॐ चम्पकाशोकपुन्नागमालसी विलतत्कदायै नमः। ॐ आकारत्रयसम्पन्नायै नमः। ॐ नारायणसमाश्रितायै नमः। ॐ श्रीमदष्टाक्षरीमन्त्रराजस्थितमनोरथायै नमः। ॐ मोक्षप्रदाननिपुणायै नमः। ॐ मन्त्ररत्नाधिदेवतायै नमः। ॐ ब्रह्मण्यायै नमः। ॐ लोकजनन्यै नमः। ॐ लीलामानुषरूपिण्यै नमः। ॐ ब्रह्मज्ञायै नमः। ॐ अनुग्रहायै नमः। ॐ मायायै नमः। ॐ सच्चिदानन्दविग्रहायै नमः। ॐ महापतिव्रतायै नमः। ॐ विष्णुगुणकीर्तनलोलुपायै नमः। ॐ प्रसन्नार्तिहरायै नमः। ॐ नित्यायै नमः। ॐ वेदसौधविहारिण्यै नमः। ॐ श्रीरङ्गनाथ माणिक्यमञ्जिर्यै नमः। ॐ मञ्जुभाषिन्यै नमः। ॐ सुगन्धार्थगन्धकर्यै नमः। ॐ रङ्गमङ्गलदीपिकायै नमः। ॐ ध्वजवज्राङ्कुशाब्जाङ्गमृदुपादतलाञ्चितायै नमः। ॐ तारकाकारणखरायै नमः। ॐ प्रवाळमुदुलाङ्गुल्यै नमः। ॐ कूर्मोपपेयपादोर्ध्वभागायै नमः। ॐ शोभनपार्श्विकायै नमः। ॐ वेदार्थभावविदिततत्त्वबोधाङ्घ्रिपङ्कजायै नमः। ॐ आनन्दबुद्बुदाकार सुकुल्फायै नमः। ॐ परमायै नमः। ॐ अनुकायै नमः। ॐ तेजश्रियोज्ज्वलधृतपादाङ्गुलिसुभूषितायै नमः। ॐ मीनकेतनतूनीरचारुजङ्घा विराजितायै नमः। ॐ ककुत् अज्जाणियुग्माढ्यायै नमः। ॐ स्वर्णरम्भावसक्तिकायै नमः। ॐ विशालजघनायै नमः। ॐ पीनशुश्रोण्यै नमः। ॐ मणिमेखलायै नमः। ॐ आनन्दसागरावर्तगम्भीराम्भोजनाभिकायै नमः। ॐ भास्वद्वलित्रिकायै नमः। ॐ चारुजगत्पूर्णमहोदर्यै नमः। ॐ नववल्लीरोमराज्यै नमः। ॐ सुधाकुम्भा इतस्तन्यै नमः। ॐ कल्पमालानि बभुदायै नमः। ॐ चन्द्रखण्डनखाञ्चितायै नमः। ॐ सुप्रवाळाङ्गुलीन्यस्तमहारत्नाङ्गुलीयकायै नमः। ॐ नवारुणप्रवाळाभपानिदेशसमुञ्चितायै नमः। ॐ कम्बुकण्ठ्यै नमः। ॐ शुचुमुखायै नमः। ॐ बिम्बोष्ठ्यै नमः। ॐ कुन्ददन्तयुजे नमः। ॐ कारुण्यरसनिष्यन्दिनेत्रद्वयसुशोभितायै नमः। ॐ मुक्ताशुचिस्मितायै नमः। ॐ चारुचाम्पेयनिभनासिकायै नमः। ॐ दर्पणाकारविपुलकपोलद्वितयाञ्चितायै नमः। ॐ अनन्तार्कप्रकाशोद्यन्मणिताटङ्कशोभितायै नमः। ॐ कोटिसूर्याग्निसङ्काशनानाभूषणभूषितायै नमः। ॐ सुगन्धवदनायै नमः। ॐ सुभ्रुवे नमः। ॐ अर्धचन्द्रललाटिकायै नमः। ॐ पूर्णचन्द्रननायै नमः। ॐ नीलकुटिलालकशोभितायै नमः। ॐ सौन्दर्यसीमायै नमः। ॐ विलसत्कस्तूरीतिलकोज्ज्वलायै नमः। ॐ धगद्धगायमानोद्यन्मणिसीमन्तभूषणायै नमः। ॐ जाज्वल्यमानसद्रत्नदिव्यचूडापदंसकायै नमः। ॐ सूर्यार्धचन्द्रविलसद्भूषणाञ्चितवेणिकायै नमः। ॐ निगन्निगद्रत्नकुञ्चपाञ्चस्वर्णनिचोलिकायै नमः। ॐ सद्रत्नाञ्चितविद्योतविद्युत्कुञ्जाभशाटिकायै नमः। ॐ अत्यर्काणलतेजोधिमणिकञ्चुकधारिण्यै नमः। ॐ नानामणिगणाकीर्णहेमाङ्गणशुभूषितायै नमः। ॐ कुङ्कुमाकरकस्तूरीदिव्यचन्दनचर्चितायै नमः। ॐ शोचितोज्ज्वल्यविविधविचित्रमणिहारिण्यै नमः। ॐ असङ्ख्येयसुखस्पर्शसर्वातिशयभूषणायै नमः। ॐ मल्लिकापारिजातादिदिव्यपुष्पस्रकञ्चितायै नमः। ॐ श्रीरङ्गनिलयायै नमः। ॐ पूज्यायै नमः। ॐ दिव्यदेशसुशोभितायै नमः। ॐ श्रीरङ्गनायक्यै नमः। ॐ गोदायै नमो नमः। अथ गोदा अष्टोत्तरशतनामावलिः समाप्तः।